श्री गुरुभ्यो नमः। ओम नमः पाणिनिकात्यायन पतंजलि शब्द विद्या संप्रदाय मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते। इदानीं रुप्रकरण संबद्धतया यानि सूत्राणि वर्तन्ते तत् प्रचलति किल। तत्र आदौ अत्रानुनासिकः पूर्वस्य तु अनुनासिकात् परोनुस्वारः समस्सुटि संस्कर्ता ततः परं संपुङ्खानां सो वक्तव्यः इति कृत्वा समस्सुटि इत्यस्य उदाहरणं संस्कर्ता इति आसीत्। अनन्तरं पुंशब्दविषये पुंस्कोकिलः पुंस्पुत्रः इति एतद्वयं यः अस्माकं सम्पन्नं। ततः परम् इदानीं संपुङ्खानाम् इत्युक्ते कान् इति शब्दः वर्तते किल, तत्र तदपि आगमिष्यति। तन्मध्ये अन्यदेकं सूत्रम् इदानीं नश्चव्यप्रशान् इति वर्तते, ततः आरभ्य अस्माभिः द्रष्टव्यम्। एवं नाम इदानीं यानि सूत्राणि वर्तन्ते सर्वत्रापि ऋत्वं भवति, ततः परं यथा यथं यत् प्राप्नोति तस्य प्रसङ्गः भवति। प्रकृते सूत्रमस्ति नश्चव्यप्रशान् इति। नः छवि अप्रशान् इति वर्तते। नः छवि अप्रशान्, नः इति षष्ट्यन्तं, छवि इति सप्तमी वर्तते पूर्वसूत्रात्। कुमः खय्यं परे इत्यतः अम्परे इति अनुवर्तते, तत् तस्य विशेषणम्। अतः अम्परे छवि इत्यर्थः आगच्छति। कीदृशछवि इत्युक्ते अम्परे छवि। नः इत्युक्ते षष्ट्यन्तं किल, तर्हि नकारान्तस्य इत्यर्थः। नकारान्तस्य पदस्य, पदस्य इति अधिक्रियते तद्वशात् नकारान्तस्य पदस्य, नान्तस्य पदस्य अथवा पदान्ते विद्यमान नकारस्य, पदान्ते यः नकारः अन्ते भवति तस्य अर्थो तथा। पदस्य रुः स्यात्, मतुवसो रुः सम्बुद्धो इत्यतः रु इति अनुवर्तते। तर्हि नकारान्तस्य पदस्य इत्युक्ते नकारस्य इति फलति, फलोन्त्यस्य इति, अथवा पदान्ते विद्यमानस्य नकारस्य इति वा उच्यते फलितार्थतया। रुः स्यात् न तु प्रशान् शब्दस्य, अप्रशान् इति अस्ति। नाम प्रशान् इति शब्देपि नकारान्तं पदं प्रशान् इति, तत्र अन्तिमः नकारः भवति अलोन्त्य परिभाषया नकारस्य तत्रापि प्राप्नोति अम्परे छवि। परन्तु प्रशान् शब्दं विहाय तत्र अन्यत्र सर्वत्रापि नान्तस्य पदस्य ऋत्वं विधेयम् इत्यर्थः फलति। सुलभं सर्वं। नः इति षष्ट्यन्तं पदस्य अधिक्रियते, तस्मात् नकारान्तस्य पदस्य। मतुवसोरुः सम्बुद्धो इत्यतः रुः इति अनुवर्तते, तस्मात् नकारान्तस्य पदस्य ऋत्वं भवति। कदा भवति? निमित्तं किं? छवि इति अत्र वर्तते सप्तम्यं। पूर्वसूत्रात् अम्परे इति अनुवर्तते, तर्हि अम्परे छवि, अम्परे छवि ऋत्वं प्रवर्तते प्रशान् शब्दं विहाय, सः अर्थः। अतः नश्चव्यप्रशानं परे छवि नकारान्तस्य पदस्य रुः स्यात्, न तु प्रशान् शब्दस्य इति तत्र पर्युदासः कृतः। प्रशान् शब्दं विहाय अन्यत्र प्रवर्तते। एवम् उदाहरणं शार्ङ्गीं छिन्धि इति वर्तते। शार्ङ्गीं छिन्धि इति, अत्र शार्ङ्गीं छिन्धि इत्यत्र अनुनासिकः अनुस्वार एतद्वयं, यतोहि रूपप्रकरणे एतदुभयमपि प्रवर्तते किल, तस्मात् एवमेव चक्रीं स्त्रायस्व चक्रीं त्रायस्व इति, चक्रीं स्त्रायस्व इति रूपद्वयं तत्र। तर्हि शार्ङ्गीं छिन्धि इति अस्ति। शार्ङ्गीम् इत्यत्र नकारान्तं पदं शार्ङ्गीं छिन्धि इति। तर्हि छवि इत्युक्ते छकारः परत्वेन अस्ति, छौ प्रत्ययः इकारः वर्तते, तर्हि अम्परः छौ वर्तते। एवम् अम्परः छौ भवति, तस्मात् अम्परे छवि शार्ङ्गीम् इति नकारस्य ऋत्वं भवति। एवं पदान्ते विद्यमानस्य
तर्हि शार्ङि इदानीं नकारः नास्ति, रुत्वं जातं खलु, रु शार्ङ्गिर् छिन्धि, ततः अत्रानुनासिकपूर्वस्य तु वा अनन्तरम् अनुनासिकात् परो अनुस्वारः इति कृत्वा पक्षे अनुनासिकः अनुस्वारश्च एवं रुत्वं भवति, ततः परं विसर्गः एवं, ततः परं विसर्गः, क्रमः स एव सर्वत्र। तर्हि विसर्गः क्रियते केन? करवसानयो विसर्जनीयः। विसर्गः भवति, विसर्गानन्तरं विसर्जनीयस्य सः इति सत्वम् एवं। तर्हि शार्ङ्गी इति आसीत्, शार्ङ्गिः शार्ङ्गिस् इति जातम्, इदानीं विसर्गस्य सत्वं कृतं, ततः श्चुत्वम्। आचार्य आम् आचार्य उच्यताम्। एतदपि विकल्पेन भवति खलु? किं तद्? विकल्पेन किं विकल्पेन भवति? शाङ्घ्रिच्छन्दी शाङ्गिर्छन्दी तदेव पदद्वयम् अस्ति खलु? तदेव, एकत्र अनुनासिकः वर्तते, एकत्र अनुस्वारः अस्ति। विकल्पेन नास्ति। विकल्पः अनुनासिक अनुस्वारयोः विकल्पः नाम ऋत्वात् प्राग् यः अनुनासिकः भवति तत्र अनुनासिक भवति, पक्षे तावत् अनुस्वारः भवति। यतोहि अनुनासिकं विहाय इति अस्ति खलु, अत्र अनुनासिकपूर्वस्य तु वा अनुनासिकात् परोनुस्वारः इति। तर्हि अनुनासिकं विहाय पक्षे अनुस्वारः विधीयते। अवगतं वा? अस्तु अस्तु, अवगतम् अवगतम्। सर्वत्र क्रमेण स एव सर्वं प्रवर्तते किल। इदानीं प्रथमतः अस्माभिः संस्कर्त इत्यत्रापि अनुनासिकः आसीत्, संस्कर्त अनन्तरम् अनुस्वारश्च आसीत्, संस्कर्त इति। तद्रीत्या सर्वत्रापि इदानीं रुप्रकरणे सूत्रद्वयं प्रवर्तते। एकदा अनुनासिकः भवति, एकदा अनुस्वारः भवति, तावदेव। तर्हि विसर्गः सत्वं, ततः परम् इदानीं वयं यः सकारः वर्तते तर्हि तोष्टुनाष्टुः इति। सकार तवर्गयोः, सकार चवर्गाभ्यां योगे इत्युक्ते तत्र शकारः अस्ति चवर्गीयः, शकार चवर्गौ स्तः इति कृत्वा सस्य षत्वं भवति। सस्य षत्वं भवति चेत् शाङ्छिन्धि इति, अनुस्वारः भवति शाङ्छिन्धि इति रूपद्वयम् एवं। चारणे ईषदेव तत्र अनुनासिकं किञ्चित् मुखनासिकावचनो अनुनासिकः इति किल, तत्र नासिकया तत्र उच्चार्यते, अनुस्वारः सामान्यतया तथा वर्तते इति एवमस्ति। एवमेव चक्रींस्त्रायस्व इति वर्तते। तदिदानीं प्रदर्शयामि, एतत् सूत्रम् अत्रैव इदानीं। पश्यन्तु सूत्रं कथमस्ति। अच्छव्यप्रशान्त एवं नच्छव्य प्रशान्त इति। अत्र किं किम् अनुवर्तते? मतोऽसोरुसम्बुद्धो इत्यतः रु, अनन्तरं उमाखय्यं परे इत्यतः अम्परे, तत्र तथैव विग्रहः अम्परः यस्मात् अन्यपदार्थः भवति छौ। तर्हि नः इति षष्ठ्यन्तं भवति एवं। नः छवि इति सप्तमी। छवि अप्रशान एतद् विहाय, प्रशान शब्दं विहाय, अतः अत्रैव अस्माकं अस्ति।
प्रशांत शब्दं विहाय अप्रशांत इति परियुदा अस्ति किल तर्हि प्रशांत शब्दं विहाय यतोहि प्रशांत शब्दोऽपि नकारान्तः भवति तर्हि पदस्य इति अधिक्रियते अत्र पदस्य इति अधिकारः वर्तते तर्हि पदस्य इति षष्ठी अत्रापि षष्ठी किल तर्हि किं भवति पदान्तस्य नस्य इत्यर्थः आगच्छति नकारान्तस्य पदस्य अथवा पदान्तस्य नस्य छवि अम्परे एतदपि सप्तम्यन्तम् एतदपि सप्तम्यन्तम् तर्हि परत्वेन इति स्वीक्रियते किल तर्हि अम्परे छवि इत्यर्थः आगच्छति अम्परः यस्मात् छौ वर्णात् तादृशः अम्परः छौ तस्मिन् अम्परे छवि पदान्तस्य नस्य किं भवति वृत्वं भवति इति अस्ति प्रकृते पश्यन्तु शार्ङ्गिन् इति अस्ति अनन्तरं छिन्धि शार्ङ्गिन् छिन्धि इति अत्र शार्ङ्गिन् छिन्धि इति यद् वर्तते तत्र क्रमेण पश्यन्तु अत्र नकारः नकारान्तं पदम् अतः छिन्धि इत्यत्र कथमस्ति छकारः वर्तते एवम् अनन्तरम् इकारः अस्ति तर्हि अम् परत्वेन वर्तते यस्मात् छौ प्रत्याहारस्थवर्णात् तादृश अम्परे छवि तर्हि इदं सूत्रं प्रवर्तते सूत्रं भवति शार्ङ्गिन् इति नकारस्य ऋत्वं रेफः उकारः इत्संज्ञकः छिन्धि इति वर्तते ततः किं कर्तव्यम् इदानीं विसर्गः अवसानयोर्विसर्जनीयः विसर्गः भवति चेत् शार्ङ्गि रेफस्य अत्र विसर्गः जायते किल अयं विसर्गः शार्ङ्गि छिन्धि ततः कर्तव्यम् इदानीं सत्वं विसर्जनीयस्य सः सत्वं भवति शार्ङ्गिस् छिन्धि एवं तन्मध्ये अत्र इदम् अस्माभिः द्रष्टव्यम् एतद् यद् वर्तते किल अनुनासिका पूर्वसितो अनुस्वारात् परोनुस्वारः अनुनासिकात् परोनुस्वारः इति एतत् सूत्रं नाम यदा ऋत्वं भवति अत्रैव एतस्मात् प्रागेव अस्माभिः एवं कर्तव्यम् नाम तत्तु अनुनासिकः पूर्वस्य पूर्व अनुनासिकात् परोनुस्वारः इति ततः प्रागेव इदानीम् अस्यामवस्थायां शार्ङ्गि इति अस्ति किल एवम् अत्र अनुनासिकचिह्नं दृश्यते अनन्तरं एकवारमत्र अनुस्वारः च दृश्यते एवम् अनुस्वारोऽपि अस्ति इदमपि अस्ति युगपदे एव एतद् भवति अस्याम् अवस्थायाम् इदानीं
अवसाने विसर्जनीयः इति क्रियते तर्हि अत्र तदेव अनुनासिकः अनुस्वारः अनुस्वारः अत्र च एवं विसर्जनीयस्य सः इति क्रियते तर्हि विसर्गस्य स्थाने सकारः जातः शाङ्गिः इति जातम् इदानीम् अत्र अन्यत् किमपि न प्राप्नोति केवलं विकल्पः इत्युक्ते इदानीं भवद्भिः पृष्टं खलु अनुनासिकः अनन्तरम् अनुनासिकात् परः अनुस्वारः इति तदत्र अत्रैव नाम ऋत्वात् प्राक् तत् प्रवर्तते तावदेव अत्र अनुनासिकः वर्तते अत्र अनुस्वारः वर्तते इति तोष्णाश्चुः इति क्रियते चेत् आङ्गी इति वर्तते अनन्तरं इति एतत् रूपद्वयम् एवम् अनन्तरं द्वितीयम् उदाहरणं तत्र वर्तते चक्रिन् आयस्व एवम् अत्र पश्यन्तु नान्तं पदमस्ति अनन्तरं प्रायस्व इत्यत्र त्र इति वर्तते खलु तर्हि त्र इत्यत्र तकारः रेफश्च तर्हि अं परः छौ वर्णः अयं वर्तते अयं तु अं प्रत्याहारे अन्तर्गतः भवति अं परः छौ वर्णः अयं भवति तकारः तस्मात् अं परे छवि आदौ तावत् नक्षव्यप्रशान् नक्षव्यप्रशान् इति ऋत्वं क्रियते ऋत्वं भवति चेत् चक्री प्रायस्व इति वर्तते अनन्तरं सूत्रद्वयमत्र इतः आनयति अनुनासिकः पूर्वस्य द्वा अनुनासिकात् पूर्वानुस्वारः इति तर्हि अयम् अनुनासिकः चक्री अत्र अनुस्वारः ततः चक्री चक्रीर् इति नाम अयं रेफः अस्ति खलु नाम अयं रेफः उभयत्र तत्र एवं भवद्भिः न चिन्तनीयं नाम अत्र रेफः अस्यैव भवति ततः परं प्लस् इति युगपत् प्रदर्शनाय मया एवं क्रियते तावदेव चक्रीर् आयस्व एवं वर्तते ततः परं किं कर्तव्यं प्रवसानयोर्विसर्जनीयः विसर्गः भवति विसर्गः इत्युक्ते रेफस्य विसर्गः किल इदानीम् एवं जातम् अनन्तरं विसर्जनीयस्य सः सत्वं भवति
कथं भवति चेत् विसर्गस्य स्थाने सकारः अनन्तरं सकारः एवं महोदय आम् तत्र चक्रीं प्रस्त्राणस्व इत्यत्र मध्ये सकारः कथं प्राप्नोति? तदेव विसर्जनीयस्य सः इति सूत्रेण किल इदानीं नाम अयं विसर्गः यः वर्तते अस्य स्थाने एव इदानीं विसर्जनीयस्य सः इति सूत्रेण सत्वं भवति। आहा त्रायस्व इति योज्यते चेत् चक्रीं त्रायस्व अनन्तरं चक्रीं त्रायस्व इति रूपद्वयं सिद्धम्। इदानीं दृष्टं किल? अनन्तरमत्र अप्रशान् इति वर्तते। पदस्य इति अनुवर्तते इत्यपि मया उक्तं खलु, पदस्य इति अधिक्रियते। तत्र पदस्य इति किं? तत्र प्रश्नः भवति पदस्य इति किमर्थम् अनुवर्तनीयम् इति, तस्य अधिकारः किमर्थमिति। पदस्य इति किमर्थम् इत्युक्ते तत्र लिखति उदाहरणं दत्तं हन्ति। तत्र हन्ति इत्यत्र कथं वर्तते? हन् इति अस्ति, अनन्तरं ति इति वर्तते। हन् इति पदं नास्ति, नान्तं तु वर्तते इदं, परन्तु नान्तं पदं नास्ति। अन्यथा अत्रापि किं स्यात्? अम्परः छौ अत्र वर्तते, तर्हि अत्रापि ऋत्वविधिः स्यात्। अतः हन्ति इति यदस्ति तत्र तावत् पदान्ते अयं नकारः नास्ति इति कारणात् प्रकृते ऋत्वं न भवति इति पदस्य इति कथनस्य तात्पर्यम्। अम्परे किं? तत्र पृच्छति अम्परे किं नाम विशेषणं दत्तं खलु, छौ वर्णः भवति परत्वेन तावता प्रवर्तते इति न, केवलं छौ भवति चेदेव तत्र ऋत्वविधिः स्यात् इति नास्ति। अम्परः छौ स्यात्, एवम् अम्परः छौ स्यात्। तर्हि अम्परः छौ इत्युक्ते कुतः आरभ्य खफ इति वर्तते खलु, खप छठ चटतौ इति। तत्र छकार ठकार थकार चकार टकार तकार इति छौ इत्युक्ते तद् भवति। तस्मात् नाम खकारः फकारः कवर्ग पवर्ग कपय इति अस्ति किल, तत्र कप् इति वर्तते, कप इति। तत्र कवर्ग पवर्गयोः त्यक्त्वा अन्यद् वर्गत्रयमस्ति, चवर्गः टवर्गः तवर्गः, तेषां प्रथमद्वितीयवर्णाः छौ वर्णाः, एवं वर्तते। तर्हि अम्परे छवि एव भवति। अम्परे इति नोच्यते चेत् इदानीं किं भवति? केवलं छौ वर्णः अस्ति तावतापि ऋत्वविधिः स्यात् इति। यथा सन्त्सरुः इति वर्तते, सन् इति अस्ति, अनन्तरं सरुः। सरुः इत्युक्ते खड्गमुष्टिः, खड्गमुष्टिः असिः भवति खलु, सोर्ड्, तस्य गृहीतुं नाम अस्माभिः यतः गृह्यते तद् मुष्टिः, तद् सरुः नाम खड्गमुष्टिः इति तत्र लिखितम्। अतः सरुः इत्यत्र पश्यन्तु, तकारः वर्तते, अयं कीदृशः वर्णः भवति? तकारः छौ एव, परन्तु यः सकारः वर्तते ततः परम् अयं सकारः अं नास्ति। अम्परे छवि एव, अयं यदि अं स्यात् तर्हि अत्रापि ऋत्वविधिः स्यात्। अतः प्रकृते संस्रुः इत्यत्र न प्रवर्तते, यतोहि अम्परे छवि, अम्परः छौ नास्ति अत्र इति। तस्मात् स्वरुः सन्स्वरुः इति अत्रापि ऋत्वं न भवति। पुनश्च अप्रशान् इति किमर्थं दत्तम्? अप्रशान् इति वर्तते किल, अप्रशान् नाम प्रशान् शब्दं विहाय पर्युदासः वर्तते, प्रशान् विहाय अन्यत्र प्रवर्तनीयम्, अन्य सर्वं कंडीशन् तथैव। तर्हि पश्यन्तु, प्रशान् तनोति इति वर्तते, प्रशान् तनोति इत्यत्र पश्यन्तु, नान्तं पदमस्ति प्रशान् इति, अतः तकारः अनन्तरम् अकारः वर्तते तनोति इत्यत्र। तर्हि छौ वर्णः वर्तते, अनन्तरं
वर्णः अस्ति पुनश्च अकारः अम् वर्तते तर्हि अम् परः छौ अत्र लब्धः परन्तु प्रशान् शब्दस्य न भवति इति कारणात् प्रशान्तनोति इति तथैव रूपं भवति अत्र तावत् अत्रापि नाम नकारस्य रुत्वं न प्रवर्तते इति अत्र दलसार्थक्यम् दृष्टं किल अवगतं जी। अवगतं किल सुलभं सर्वम् अनन्तरम् अग्रिमं सूत्रमस्ति नृन् पे इति नृन् पे इति वर्तते तत्र नृन् इति द्वितीयान्तशब्दस्वरूपं यद् वर्तते तस्य षष्ठ्यन्तं तथा शब्दस्वरूपपरं भवति षष्ठ्यन्तं नृन् इत्युक्ते नृशब्दस्य द्वितीय बहुवचनान्तं यद् भवति तत्र नकारस्य इत्यर्थः इति अर्थः तत्र स्वीकर्तव्यः षष्ठ्याः तत्र लुक् भवति इति अनन्तरं न लोपोऽपि नास्ति इति वक्तव्यम् अतः नृन् पेति नृ इति शब्दः भवति नानरो नरः इति तत्र नृन् इति द्वितीया बहुवचने तत्र द्वितीया बहुवचने नकारस्य रुत्वं भवति वा स्यात् इति अस्ति मतुवसोरुसम्बुद्धः इति रु इति अनुवर्तते एव अनन्तरम् उभयथर्क्षु इति सूत्रात् उभयथा इति अनुवर्तते तर्हि उभयथर्क्षु इति सूत्रात् उभयथा इति अनुवर्तते तस्मात् उभयथा इत्यनेन कः अर्थः ग्राह्यते कः अर्थः ग्राह्यः उभयथा भवति नाम एकवारं भवति एकवारं न भवति इति तेन विकल्पः सिद्धः अतः प्रकृते नृ इत्यस्य रुः स्याद्वा पकारे परे पे इति अस्ति खलु पे इत्युक्ते पकारे परे इति तर्हि प्रकृते नाम अन्यतरस्याम् इति पदं नास्ति वा इति पदं नास्ति बहुलम् इति तादृशं नास्ति कथं तत्र विकल्पः सिद्ध्यति इत्युक्ते अस्मात् उभयथा इति शब्दलाभः तर्हि उभयथा इति अनुवर्तते तेन उभयथा इति कथनेन किं भविष्यति उभयथा प्रवर्तते नाम अयं ऋत्वविधिः एकदा भवति एकदा न भवति तस्मात् कदाचित् इति कादाचित् कत्वात् विकल्पः सिद्ध्यति एवम् अनन्तरं नकारस्य ऋत्वं विधीयते ऋत्वं भवति चेत् अत्र अनुनासिकः पूर्वस्य तु वा अनुनासिकात् परो अनुस्वारः इति सूत्रं तु प्रवर्तते एव रुप्रकरणे एवं यदा तद् उभयमपि प्रवर्तते तदानीं किं प्राप्नोति अग्रे किं कर्तव्यम् नृन् इति वर्तते पे पकारे परे तर्हि आदौ तावत् खरवसानयोर्विसर्जनीयः इति क्रियते विसर्गः भवति विसर्गस्य विसर्जनीयः सः इति विसर्जनीयस्य सः इति सूत्रम् आरब्धं तर्हि विसर्जनीयस्य सः इति सत्वं विधेयं वा इत्युक्ते तत्र अन्यदपि कार्यं प्राप्नोति तदेतत् पुमःखय्यं परे इत्यत्र तदागतमेव किमागतं सत्त्वपरिदासात् कप्पयोः प्राप्तौ इत्यादिरीत्या नाम कुप्पो कप्पो च इति कुप्पो कप्पौ च इति सूत्रेण विसर्गः कवर्गे पवर्गे च परे विसर्जनीयस्य क्रमात् जिह्वामूले उपध्मानीयो स्तः इति अनन्तरं चाद्विसर्गश्च इति वर्तते तर्हि तत्र तत्सूत्रमपि अत्र प्रवर्तनीयं तर्हि एतावत्पर्यन्तं बुद्धौ स्थापयन्तु आदौ नृन् इति वर्तते नृन् पाहि नृ इति शब्दः नाम नृ इत्यस्मात् नृ इत्यस्य प्रातिपदिकात् यदा द्वितीया बहुवचनं तदानीं नृन् इति भवति पाहि इत्यत्र पकारः वर्तते तस्याम् अवस्थायाम् आदौ नृन् पे इति सूत्रेण नकारस्य ऋत्वं भवति ऋत्वं भवति चेत् नृ पाहि अनन्तरम् अनुनासिकः अनुस्वारविकल्पश्च क्रियताम् एवं मध्ये तावत् कृत्वा रेफस्य खरवसानयोर्विसर्जनीयः इति विसर्गोऽपि क्रियताम् अनन्तरं विसर्जनीयस्य सः इति प्राप्ते एतावत्पर्यन्तं बुद्धौ स्थापनीयं ततः परम् इदं सूत्रम् उप्पो कप्पौ च उप्पो अक्कप्पौ च इति वर्तते अर्धविसर्गः पूर्णविसर्गः नास्ति
एवं तदेव कुप्वोः इति वर्तते किल अत्र कुप्वोः इति छेदः एवं रीत्या वर्तते अनन्तरं तत्र कुप्वोः कुप्वोः इति तत्र विसर्गः यः भवति सः विसर्गः यः वर्तते खर्परत्वेन वर्तते किल जिह्वामूली उपद्मानीयं तेषां तर्हि खर्परविसर्गः इति जिह्वामूल्यस्य शर्षु पाठः कृतः जिह्वामूली उपद्मान अयोगवाहानाम् अट्सु अट्सु अनन्तरं षट्सु च पाठः कृतः तस्मात् खरवर्ण खर्त्वं तेषां वर्तते तस्मात् विसर्गस्य खर्परे शरि वा विसर्गलोपो वक्तव्यः खर्परे शरि विसर्गस्य लोपः वक्तव्यः इति अग्रे आगमिष्यति विसर्गसन्धिप्रकरणे तस्मात् कुप्वोः इत्यत्र विसर्गः न श्रूयते एवमस्ति स्थितिः तर्हि कुप्वोः नाम कवर्गपवर्गयोः तस्मात् कवर्गे पवर्गे च इति अर्थः लब्धः एवं कवर्गे पवर्गे च परे विसर्जनीयस्य सः इत्यस्मात् विसर्जनीय इति अनुवर्तते किल तर्हि विसर्जनीयस्य किं भवति कपाभ्यां प्राग् अर्धविसर्गसदृशौ जिह्वामूली उपध्मानीयौ तर्हि कवर्गः भवति चेत् जिह्वामूलीयः पवर्गः भवति चेत् उपध्मानीयः इति तत्र वक्तव्यम् एवं तद्रीत्या अत्र अनन्तरं को कप्पौ च इति अस्ति को अक्पौ च तर्हि चकारेण विसर्गोऽपि विसर्जनीयस्य स इति विसर्जनीयः अनुवर्तते किल तर्हि चकार तो एतद् भवति 8337 विसर्जनीयस्य सः इति भवति 8334 एवं तर्हि विचाद् विसर्गोऽपि भवति अतः अत्र पञ्चरूपाणि भविष्यन्ति महोदय हा अस्मिन् सूत्रसङ्ख्या अष्टाध्याय्यां किं भोः तदेव 8337 कुप्वो कप्पौ च इति अस्ति किल तस्य 8337 भवति अतः चाद्विसर्गः इति वर्तते अनन्तरम् अत्र एका पङ्क्तिः अस्ति येन न प्राप्तन्यायेन विसर्जनीयस्य स इत्यस्यैव अपवादोऽयं न तु शर्परे विसर्जनीयः इत्यस्य तेन वासक्षोमम् इत्यादौ विसर्ग एव इति एषा पङ्क्तिः या वर्तते अस्याः पङ्क्तेः अर्थम् अनन्तरं विवृणोमि आदौ तावत् रूपाणि पश्यामः यतोहि एतत् सर्वं नाम एतत् सूत्रं यदा प्रवर्तते तावत् अस्माकं रूपाणि तु सिद्ध्यन्ति रूपाणि साधयित्वा ततः परम् एतादृशविचारं करिष्यामः तर्हि इदानीं प्रदर्शयामि पश्यन्तु प्रथमस्ति सूत्रं कुप्वोः नाम पदच्छेदः कर्तव्यः चेत् कुप्वोः इति विसर्गः तत्र भवति कुप्वो अनन्तरम् अत्र अर्धविसर्गः वर्तते तदेव अर्धविसर्गविषये सुलभतया किञ्चित् एवं लिखामः अर्धविसर्गम् एवं लिखामः ततो हि कुतः तत् सिम्बल् स्वीकर्तव्यम् इत्यादिकं कुप्वो कप्पौ एवम् एवमस्ति नाम एतत् अर्धविसर्गसदृशम् इति एवं मन्यताम् यथा तत्र अस्माभिः इतः सिम्बल् स्वीकृतमासीत् किल उपरि अत्र एतत् पुनः कर्षणं कर्तव्यम् इत्यादिकं सर्वं भवति अत्र एतादृशम् एतत् तदपि कोऽपि कर्तुं शक्यते पुनः तत्र सेट् कर्तव्यं भवति महोदय हा तत्र सिम्बल् कापि कर्तुं शक्यते वा शक्यते परन्तु एतत् पेस्ट् कर्तुं शक्यते वा कापि पेस्ट् कृतं परन्तु तत् पुनः कर्षणम् इत्यादिकं कर्तव्यम् अतः एतद्वा तथा नाम केवलं सिम्बल् भवताम् अपेक्षते किल तावदेव सूत्रम् एवं वर्तते कर्तव्यं चेत् द्रष्टुं सम्यक् वर्तते एतादृशमपि ये फोण्ट् निर्मातारः सन्ति किल तैः एतद्विषये अपि यत्नः विधेयः एवं कर्तव्यम्
एतदेकं ಮತ್ತು एतत् पश्यन्तु अत्र आगच्छति कुत्रचित् धावति तत्र सेट् कर्तुमेव अत्र आगतम् इदं तावत् अत्र नेतव्यं तत्र बहु समयः गच्छति एतदत्र एव आनयम् समयः गच्छति भोः किं समयः गच्छति मास्तु भवतां तु अवगम केवलं नाम एतत् तत् सिम्बल् यदस्ति तद् एतादृशरीत्या मया कृतं तावदेव मन्तव्यं पुनः अवगच्छति आचार्य भवान् अग्रे गच्छतु एवम् एवं तत्र क्लेशः भवति पुनः तत्र सेटिङ्ग् कर्तव्यम् अत्र कुप्पोः कप्पौ च इति अस्ति किल कप्पौ च इति अत्र तावत् विसर्जनीयः विसर्जनीयस्य इति अनुवर्तते एवं विसर्जनीयस्य सः इत्यस्मात् सूत्रः विसर्जनीयः विसर्जनीयस्य इति अनुवर्तते अनन्तरम् अत्र तावत् पदच्छेदः यदा कर्तव्यः अस्माभिः तत्रापि विचारः कर्तव्यः अनन्तरम् अन्यदेकं शर्परे विसर्जनीयः इति सूत्रमस्ति विसर्जनीयः शर्परे विसर्जनीयः इत्यस्मात् सूत्रात् विसर्जनीयः इति अनुवर्तते एतद्विहाय एतत् न अनुवर्तते एतत्तु नानुवर्तते अत्र विसर्जनीयस्य सः इति यदस्ति अत्रापि शर्पर इति तद् नानु विसर्जनीयस्य विसर्जनीय इति एतदनुवर्तते अत्र पदच्छेदः यदा क्रियते तदानीम् एवं भवति कुप्वोः इति वर्तते एवं कुश्च कुश्च कुपु कुपु तयोः कुप्वोः इति वर्तते एवं तर्हि सप्तमी वर्तते किल कवर्गे पवर्गे च तर्हि अत्र ओस् इति विभक्तिः भवति तर्हि कुप्वोः इति अस्ति अनन्तरम् अर्थविसर्गः अत्र तथा दृश्यते अर्थविसर्गः पौ इति एवं कश्च पश्च कपौ इति वर्तते इति पदच्छेदस्तु एवम् अस्ति अत्र प्रकारस्तु अव्ययम् तर्हि अत्र यः अर्धविसर्गः इत्युक्ते जिह्वामूलीय उपध्मानीयो वर्तते किल तत्र जिह्वामूलीय उपध्मानीयानां किम् अस्ति खर्परत्वात् विसर्गः आदौ नाम ओस् इति अत्र तावत् कुप्वोः इत्यत्र ओ स इति वर्तते कुप्वोस् इति अस्य सकारस्य आदौ किं क्रियते विसर्गः क्रियते एवं सकारस्य विसर्गः जातः विसर्गस्य अयं यः जिह्वामूलीयवर्णः वर्तते तस्य जिह्वामूल्यस्य शर्सु पाठः कृतः भाष्ये अयं पक्षः वर्तते जिह्वामूलीयस्य शर्षुपाठः वर्तते शर्षुपाठः स्वीकृतः अयोगवाहाः इति कृत्वा तर्हि शर्षु उपसंख्यातत्वेन खर् वर्णत्व शर् इत्युक्ते शर् इति अस्ति किल तर्हि शर्वर्णाः एते भवन्ति तर्हि खर्त्वमपि आयातम् अतः तस्य इदानीं किं भवति खर्परे शरि अयम् इदानीं खर् भवति ककारः किल ककारः खर् भवति ततः प्राग् अर्धविसर्गो तर्हि खर्परे शरि इति वर्तते तर्हि शर्वर्णाः एते एवं स्थितिः मन्तव्या अनन्तरं प्लस् ककारः इति एवं तर्हि अयं ककारः खर् भवति एवं इति तु निष्कास्यताम्
बन्धः भवति। एवञ्च एतेषु पाठः कृतः नाम शर्सु तस्य पाठः वर्तते। तर्हि शर् परः खर् अयं सञ्जातः इदानीं। नाम अत्र या स्थितिर्वर्तते शर् परः खर् इति जातं। तर्हि शर् परे खरि सोरि खर् परे शरि अयं शर् वर्णः खलु। तर्हि कीदृश शर् भवति खर् परः शर् भवति। तर्हि खर् परे शरि विसर्गलोपः उक्तः एवं खर् परे शरि वा विसर्गलोपो वक्तव्यः वा स्यात् इति वर्तते। तर्हि खर् परे शरि विसर्गलोपः भवति इति कारणात् वस्तुतः अत्र एवं भाव्यं उप्पोः वप्पो इति अस्ति किल तत्र एतस्मात् कारणात् अत्र विसर्गः लुप्यते। छेदे तु एवम् अस्ति परन्तु अत्र तावत् विसर्गः कुतो न श्रूयते इत्युक्ते एतादृशकारणम् एव तत् कारणमस्ति। अवगतम्? अस्तु तर्हि इदं संजातं। तर्हि कुप्वोः इति सप्तमी किल अत्र सप्तमी अस्ति तस्मात् कवर्गे कु इत्यनेन कवर्गः गृह्यते तस्मात् कवर्गे पवर्गे च परे एवं कवर्गे पवर्गे च परे विसर्जनीयः अत्र वर्तते। विसर्जनीयस्य किं भवति हेतौ विश्वामूलीय उपध्मानीय एवं विसर्जनीयस्य विश्वामूलीय उपध्मानीयो विश्वामूलीय उपध्मानीयो भवतः अनन्तरं चकारः अत्र वर्तते किल सूत्रे अव्यये तेन शर्परे विसर्जनीयः इति सूत्रात् विसर्जनीयः न वर्तते। तथा चात् नाम चकारात् विसर्गश्च भवति। तर्हि अनेन सूत्रेण कार्यद्वयम्। इदानीं रूपं साधयामः। एतावत्पर्यन्तम् अस्माकं यदपेक्षते तावत् आगतं। तर्हि पश्यन्तु अत्र नृन् पाहि अत्र नृन् पे इति सूत्रमस्ति। प्राक् नृन् पे इति सूत्रमस्ति किल अत्र पे इत्युक्ते पकारे परे इति अर्थस्तु आगच्छति। नृन् इत्यत्रापि या षष्ठी न श्रूयते खलु अत्र षष्ठ्याः लुग् वर्तते अनन्तरं नकारस्य लुग् अपि श्रोत्रत्वात् नास्ति एवं। तर्हि नृन् इत्युक्ते किं वक्तव्यं नृन् इति द्वितीया बहुवचनान्तं यः शब्दः वर्तते नृन् इति तस्य नकारस्य इत्यर्थः एवं। तर्हि नृन् पाहि इत्यवस्थायाम् आदौ सूत्रं नृन् पे इत्यनेन ऋत्वं भवति विकल्पेन भवति ऋत्वं वा ऋत्वं विकल्पेन भवति। तर्हि ऋत्वं यदा विकल्पेन भवति तर्हि नृ पाहि इति वर्तते। अनन्तरं तत् सूत्रद्वयम् आनयन् यदा ऋत्वं भवति तदानीम् एतत् प्रवर्तते एव। अनुनासिकपूर्वसितो वा अनुनासिकात् पूर्वनुस्वारः तर्हि नृ आदौ तावत् अनुनासिकः एवं अनन्तरम् अनुस्वारः एवं रेफः अत्र अस्ति एव नाम अयं रेफः उभयत्र नो चेत् एवमेव लिख्यतां चिन्ता नास्ति इतोपि तत्र भवतां भ्रमः न स्यात् एवं क्रियतां चिन्ता नास्ति।
पाहि इति वर्तते। अनुनासिकः अनुस्वारस्य जातः, ततः परं अवसानयोर्विसर्जनीयः। अवसानयोः विसर्जनीयः। तर्हि रेफस्य विसर्गः। रेफस्य विसर्गः जातः। एवम् अनन्तरं विसर्जनीयस्य सः इति प्राप्ते विसर्गस्य सत्त्वं प्राप्नोति। नाम अयं यः विसर्गः वर्तते किल, अस्य स्थाने सत्त्वं प्राप्नोति। तर्हि सत्त्वे प्राप्ते इदं सूत्रम् इदानीम् अस्माकं वर्तमानम् इदम्। इत्यनेन मूल्ये उपद्मानीयम्। अत्र तावत् पकारः अस्ति खलु, तर्हि उपद्मानीयम्। तर्हि कथं भविष्यति? विसर्गस्य स्थाने एतदस्ति किल, अत्रैव भेदः आगच्छति। उपद्मानीयः जातः। एवम् तर्हि अत्र रूपद्वयम्। एवम् एतत्तु एकं रूपं, नाम अनुनासिकघटितम् अनुस्वारघटितं द्वितीयं रूपम्। अनन्तरम् अत्र पश्यन्तु, ऋत्वं विकल्पेन इत्युक्तम्। एवं ऋत्वं विकल्पेन, तर्हि ऋत्वं विकल्पेन उक्तम् इति कारणात् प्रकृते किं भविष्यति? अन्ते तत्तु नृण्पाहि इति सूत्रम्। इदानीं मध्ये तावत् अस्माभिः किं कृतम्? एतत् अत्र आगच्छति, चकारात् विसर्गः इत्युक्तं किल, चकारात् विसर्गश्च भवति। तर्हि चकारात् विसर्गः इत्युक्ते एषा या स्थितिर्वर्तते, विसर्जनीयस्य सः इति प्राप्ते एतदेव इदानीं तत्र वक्तव्यम्। एतत्तु प्रथमं रूपं भवति, त्वन्पाहि इति नम्बर् 1 प्रथमं रूपं। द्वितीयं रूपम् एतत्तु कस्मिन् पक्षे? यदा उपध्मानीयः भवति तदानीम्। अनन्तरम् अनेनैव कुप्वः कप्पौ च इति सूत्रेणैव विसर्गोऽपि क्रियते। एवम् इत्यनेन विसर्गोऽपि क्रियते। विसर्जनीयः इति अनुवर्तते इत्युक्तं किल, तर्हि विसर्गः एव, तर्हि विसर्जनीयस्य सः इति सत्त्वे प्राप्ते विसर्गस्य पुनः विसर्ग एव क्रियते। तर्हि एतादृशम्। इदं तृतीयं रूपम्। इदं चतुर्थं रूपम्। एवम् अनन्तरं यतोहि एतत् अयं विसर्गः कथं दृश्यते? रेफस्य स्थाने ऋत्वस्य स्थाने जातः खलु, ऋत्वस्यैव विकल्पः आदौ एव उक्तम् अस्माभिः। पश्यन्तु, नृण् इति ऋत्वं विकल्पेन, तर्हि तस्याम् अवस्थायां यदा ऋत्वं न भवति तर्हि अन्यत् किमपि न प्रवर्तते। नृण् पाहि इति विकल्पेन ऋत्वस्य भावे, विकल्पेन
ऋत्वस्य अभावे षण्पाहि तावदेव। यतोहि यदा ऋत्वं न भवति तर्हि अनुनासिक अनुस्वारादिकं किमपि न जायते, तर्हि इदं भवति पञ्चमं रूपम्। एवं स्पष्टम् अवगतं किल? अवगतं? ओके। अत्र किं कः प्रश्नः? ओके ओके, तर्हि भवद्भिः ज्ञायते किल सर्वं। श्रोत्रत्वान् न लोपः, तदेव श्रोत्रत्वादेव न लोपः। नाम सूत्रमस्ति इति कारणात् श्रोत्रत्वादेव वक्तव्यम्, अन्यथा प्रत्ययलक्षणम् इत्यादिकं न स्यात् इति सत्यमेव। अस्तु, तर्हि एतावत्पर्यन्तम् अवगतम्। इदानीं या पंक्तिः वर्तते, येन न प्राप्तन्यायेन विसर्जनीयस्य सः इत्यस्य अपवादोऽयम्, एतस्य विवरणम् अपेक्षते। किमर्थम् एषा पंक्तिः आरब्धा? इदानीं पश्यन्तु, विसर्जनीयस्य सः इति सूत्रं वर्तते। किं कथयति? खरिपरे विसर्जनीयस्य सः स्यात्। सौत्रत्वादेव न लोपः भवति इति किल? न लोपः न भवति इति नास्ति। सत्यं, न लोपस्य अभावः इति तदेव आदौ उक्तं खलु। न लोपोऽपि तस्मादेव, अन्यथा प्रत्ययलक्षणम् आश्रित्य तत्र लोपोऽपि स्यात् किल। षष्ट्याः सूत्रः लुक् भवति, न लोपाभावोऽपि सूत्र एव इति वक्तव्यं तत्र। इदानीं विसर्जनीयस्य सः इति यद् वर्तते, तर्हि विसर्जनीयस्य सः इति कदा आरब्धं? विसर्जनीयस्य सः इति खरिपरे विसर्जनीयस्य सः स्यात्। एवम्। अतः कुप्पो गप्पो इत्यत्रापि किमस्ति? कवर्गे पवर्गे च परे, तर्हि खरवर्णावयव यतो वर्तते, ककारः पकारः। तस्मात् विसर्जनीय येन न प्राप्तन्यायेन विसर्जनीयस्य सः इत्यस्य अपवादोऽयम्, न तु शर्परे विसर्जनीयस्य। शर्परे विसर्जनीयः इति अग्रे आगमिष्यति। तत्र शर्परे विसर्जनीयस्य विसर्जनीय एव वा स्यात् इति अस्ति तत्र। अग्रे विसर्गसन्धिप्रकरणे प्रथममेव सूत्रम् आगमिष्यति। शर्परे खरि विसर्जनीयस्य विसर्जनीय एव, न तु अन्यत्। कत्सुरु घ्ना घन क्षो भण इत्यादिकं। तर्हि खरि शर्परे खरि तथा वर्तते। शर्परे खरि, तर्हि तत्रापि खर् वर्तते, अत्रापि खर्वर्णः ककारः पकारश्च वर्तते। तर्हि प्रकृते किं द्रष्टव्यं? येन न प्राप्तन्यायस्य तु विचारः इतः प्रागपि अस्माभिः मित्रस्थलेषु कृतमेव। सः विचारः कृत एव किल। येन न प्राप्तन्यायेन यत्कर्तृक अवश्यप्राप्तौ यो विधिरारभ्यते सदस्य अपवादो भवति इत्यादिकम्। आद्गुणः इत्यादिकं तत्सर्वं तद्विषये वृद्धिरेचि आद्गुणः इत्यादि, तत्रापि एतस्य लक्षणस्य समन्वयः अस्माभिः कृतः आसीत्। तत्सर्वं तु स्मर्यते किल। अतः इदानीं साक्षादेव कथं भवति तत् सूचयिष्यामि। येन न प्राप्ते यो विधिरारभ्यते सदस्य अपवाद इति न्यायस्वरूपम्। तर्हि इदानीं पश्यन्तु, यत्कर्तृक अवश्यप्राप्तौ इति वर्तते। येन न अप्राप्ते, नै द्वयेन अवश्यकर्तव्यता सूच्यते इत्यपि तत्सर्वम् उक्तमासीत्, पुनः स्मारयामि। तर्हि पश्यन्तु, इदानीं उप्पोः इति विधिः विसर्जनीयस्य स इत्यस्यैव अपवादः। कुतः? सत्त्वे प्राप्ते विसर्जनीयस्य सः इति सत्त्वे प्राप्ते अयं विधिः आरब्धः। सत्त्वे प्राप्ते अयं विधिः आरब्धः इति हेतोः यत्कर्तृक अवश्यप्राप्तौ यो विधिः आरभ्यते, तर्हि यत्कर्तृक अवश्यप्राप्तौ इत्युक्ते विसर्जनीयस्य स इति सत्त्वे प्राप्ते यो विधिः इत्युक्ते कुप्पो कप्पो च इति आरभ्यते, सः कुप्पो कप्पो च इति तस्य अपवादः भवति इति। न तु शर्परे विसर्जनीयः इत्यस्य। शर्परे विसर्जनीयस्य इत्यस्य तु न। कुतः? कः करोति इत्यादि स्थलेषु शर्परे खरि इति न प्राप्नोति। कः करोति इत्यादिषु शर्परे खरि न प्राप्नोति, तथापि कुप्पो इति तत्र प्राप्नोति एव। अतः तत् अप्राप्य यत्र आरम्भः शर्परे खरि इत्यादिषु,
नाम सर्परे विसर्जनीयः इत्यस्ति खलु, तर्हि सर्परेखा तु एतस्य प्राप्तिरेव नास्ति, अतः सर्परेखरी तावत् तदेव सूत्रं प्रवर्तते। अत्र न प्राप्नोति कः करोति इत्यादिषु, तस्मात् इदं सूत्रं तस्य अपवादः न भवति, परन्तु सत्त्वे प्राप्ते तु विसर्जनीयस्य सः इति सत्त्वे प्राप्ते तु अवश्यमेव प्राप्नोति तत् यत्कर्तृक अवश्य प्राप्तो, अतः सत्त्वे प्राप्ते तु अयं विधिरारब्धः इति तस्य तु अपवादत्वम् अस्य वर्तते, परन्तु अयं विधिः सर्परे विसर्जनीयः इत्यस्य अपवादः न भवति। तेन वासक्षोमम् इत्यादौ विसर्ग एव भवति, नान्यत्। वासक्षोमम् इत्यत्र किमस्ति, वासः इत्यत्र विसर्गः श्रूयते, ततः क्षोमम् इत्यत्र ककारात् शकारः वर्तते, कषः संयोगे क्ष इति किल, तर्हि ककारः खर्, परन्तु शर्परः खर्तसः भवति, अतः शर्परेखरी तु सर्परे विसर्जनीय एव भवति वा इति अन्यन्न भवति इति कारणात्, तस्मात् इदं तु तत्र तथा वर्तते इति तत्र जातम्। अनन्तरं पञ्चरूपाणि अत्र सूचितानि, कः in 141 sutra, which one of the five forms is to be taken for pronunciations? प्रोनन्सियेशन् इत्युक्ते तत्र इदानीम् अनुनासिकः अनुस्वारः नृ पाहि नृ पाहि नृ पाहि नृ पाहि नृ पाहि नृन् पाहि इत्यादि रीत्या तत्र किञ्चित् किञ्चित् भेदः तत्र वर्तते, तावदेव। उदाहरणं सर्वत्र, नाम अस्यैव सूत्रस्य उदाहरणानि केवलं नृन् पाहि इति विकल्पेन यदा उत्पन्न भवति तदेकं रूपं भवति, एवं। चकारात् किम् अर्थं महोदय? चकारात् किम् अर्थं? कुत्र चकारः? उप्पो कप्पो च इत्यत्र वा? चकारात् विसर्जनीयः। हाँ, चकारात् विसर्गः भवति, शर्परे विसर्जनीयः इत्यस्मात् विसर्गः अनुवर्तते किल, नाम विसर्जनीयः इति विसर्गः, तर्हि तस्य अनुवृत्तिर्भवति, अतः विसर्गोऽपि तत्र भवति। नाम उप्पो कप्पो च इति सूत्रेण, उप्पो कप्पौ च इति सूत्रेण विधिद्वयं, जिह्वामूल्योऽपि भवतः, अनन्तरं विसर्गोऽपि भवति। कः करोति, कः पचति, तर्हि कः करोति कः पचति इत्यादिषु कः पचति कः करोति कः पचति इति रूपद्वयं भवति। एकं क्षणं प्रदर्शयामि, स्पष्टं भवति, चिन्ता मास्तु। इदानीं भवत्याः प्रश्नः, इदानीं सामान्यम् उदाहरणं कथयामि। कः करोति, अनन्तरं पकारस्य पवर्गस्य उदाहरणं कः पचति इति वर्तते, एवम्। अत्र तावत् किं भविष्यति, अत्र उभयत्राविध कुप्पो कप्पो इति प्रवर्तते, तदानीं यदा विफामूलीयः यदा च उपध्मानीयः, तदानीं तु कः करोति इति रूपं, कः पचति इति। अत्र तु अर्धविसर्गः उच्चार्यते, कः पचति इति पूर्णविसर्गः न उच्चारणे, कः करोति कः पचति इति अर्धविसर्गतया उच्चारणीयम्। पक्षे, नाम पक्षे इत्युक्ते तत्र चकारः अस्ति खलु, विसर्गोऽपि विधीयते, तदानीम् अयमेव इदमेव रूपं भवति तत्र। विसर्गः यदा भवति, नाम विसर्गस्य सत्त्वे प्राप्ते सत्त्वं प्राप्नोति, सत्त्वे प्राप्ते विश्वामूल्यः, सत्त्वे प्राप्ते उपध्मानीयः, अनन्तरं सत्त्वे प्राप्ते विसर्गोऽपि भवति इति तद्रीत्या अस्ति, तावदेव। अवगतं महोदय, अवगतं किल? अवगतम्। अस्तु, तर्हि एतावत्पर्यन्तम् अस्माकं जातम्। उच्चारणं तु तत्र अर्धविसर्गत्वेन तत्र भवति, जिह्वामूली उपध्माने विषये उच्चारणीयम्, एवं। विसर्गः पूर्णः भवति चेत् तदानीं किञ्चित् हकारवत् ध्वनिः आगच्छति, नासिक् इति तद्रीत्या आगच्छति अर्धविसर्गः।
अस्तु, धन्यवादाः।